विमानगोपुर देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि सद्गुरु साईनाथ स्वामिने नमः ध्यायामि ध्यानं समर्पयामि रत्न सिंहासनं समर्पयामि अवाहिताभ्य सर्वाभ्यो देवताभ्यो नमो नमः प्रणामा स्वागता प्रतिमा स्थापना विमुखीकरणमुद्रास्तुतस्य ओम वादित्राय स्वाहा सूर्याय नमः मित्राय स्वाहा शिरसे स्वाहा श्रित्राय स्वाहा शिखायै रुद्राय स्वाहा ज्वालात्राय स्वाहा नेत्रभ्यामोषधे सदर्शक्राय स्वास्त्रावडे भूर्भवस्त्रामदिग्धः किरीटा कुण्डलावनबाला श्रीवत्सा कौस्तुभा चक्रा शङ्का पद्मा गदा मुद्रां सप्तदश्या पादाग्रे गरुडमुद्रां प्रदश्या देवदेव जगन्नाथा जगदानन्दकारणा आराधनार्थं देवेशा अङ्गीकृष्यते ओम त्रीणिपदा विक्रमे विष्णुर्गोपादाभ्यः ततो धर्मानि धारयन् पादयोः पाद्यं पाद्यं समर्पयामि आवः प्रन्दपृथिवीं पृथिवीभूतावनादमां ब्रह्मस्पतिर्ब्रह्मभूतावनादमां हस्तयोः अर्घ्यमर्घ्यं समर्पयामि शन्नो देवीर्विष्टय आपो भवन्तु वीतये संयोर्विस्रवन्तु मुखे आचमनीं समर्पयामि शुद्धोदकस्नानं समर्पयामि ओम शंचमे मयस्तमे प्रियंतमे नकामस्तमे कामस्तमे सोमनसस्तमे भद्रंतमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे द्रविणंतमे यन्तातमे धत्तातमे क्षेमस्तमे पंचमे प्रतिष्ठमे महस्तमे संवित्तमे ज्ञातंतमे सूस्तमे प्रसूस्तमे सीरंतमे लयस्तमर्तंतमे मतंतमे यक्ष्मंतमे रामयस्तमे जीवातस्तमे दीर्घायुक्तंतमे अनविक्तंतमे भजंतमे सुगंतमे शयनंतमे सुषातमे सुगंतमे स्वाहा ओम देवस्य त्वा सवितुप्रसवे ईश्वरार्बाहुभ्याः पूष्णाहस्ताभ्यारुन्द्रस्पत्ये वाचा यन्त्रेणाग्नि स्वां साम्राज्येनाभिषञ्चामिन्द्रस्य त्वा साम्राज्येनाभिषञ्चामि बृहस्पतेः स्वां साम्राज्येनाभिषञ्चामि भूर्भुवस्सवः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरम् आचमनीं समर्पयामि ओम नमः विष्णवे वेदानंदेवं समूढस्य भागं देवो वेदार्वां वेदार्वां साम वेदार्वां धर्म वेदार्वां मंडलार्वां सुमंडलार्वां सोमलार्वां सद्गुरु साईनाथ स्वामी नमः ओम कीमां नमः विष्णवे वेदानंदेवं समूढस्य भागं देवो ओम इंद्रार्वां कीमां विमार्वां कीमां वर्णार्वां वायुर्वां वीरार्वां विचारार्वां ईशार्वां वृषभार्वां विश्वनार्वां कडकारवां सिंहार्वां कल्यार्वां तुलार्वां वृश्चिकारवां दर्शीर्वां मकरार्वां कुम्भार्वां मीनार्वां सद्गुरु साईनाथ स्वामी नमः नानाविधपुष्पाणि समर्पयामि आवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः धूपमाग्रापयामि ओम धूर्वसिधूर्वधूर्वन्तं धूर्वतिञ्जो अस्मान् धूर्वतिन्दो वयं धूर्वामस्तं देवानामसि दशद्रव्यसमायुक्तं सुगन्धं च समनोहरं माग्रे सर्वदेवानां धूपोऽयं प्रतिविद्यतां मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानमृतागिजातमग्निं कविगं सम्राजपतिञ्जनानामासन्नापात्रं जनयन्तु देवाः दशद्रव्यसमायुक्तं सुगन्धं च समनोहरं माग्रे सर्वदेवानां धूपोऽयं प्रतिविद्यतां मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानमृतागिजातमग्निं कविगं सम्राजपतिञ्जनानामासन्नापात्रं जनयन्तु देवाः दूरसिदूर्वदूर्वन्तं दूर्वदीयो अस्मान् दूर्वदिन्दो वयं धूर्वामस्तं देवानांसि धूपवाग्रापयामि दीपं सन्दर्शयामि प्रत्यक्षस्थापित ज्योतिदीपं सन्दर्शयामि ओम भूर्भुवस्वः सत्यं सत्येन परिचिन्तयामि अमृतमस्तामृतप्रणमते स्वाहा ओम प्राणाय स्वाहा गानाय स्वाहा ज्ञानाय स्वाहा गानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिमात्मामृतत्वाय प्रथमात्मने नमः द्वितीयात्मने नमः तृतीयात्मने नमः चतुर्थात्मने नमः प्राणायामादिपञ्चभूतात्मने नमः सद्गुरुसाईनाथस्वामिने नमः नानाविधभक्षाणि वेदयामि नानाविधपञ्चफलानि वेदयामि नारिकेलघट्टर्घ्यं निवेदयामि कदलीफलं वेदीफलं काश्मीरफलं फलविशेषं निवेदयामि पूगीफलसमायुक्तं नागं वेदलेदं कठोरदुर्गसंयुक्तं ताम्बूलं प्रतिष्ठिताम् ॐ मधुवातार्काय मधुक्षरं दशन्दवः मात्रेण सन्तोषदेः मधुरक्तमदोषधि मधुमत्सात्तिभगम्भरः मधुद्यौरस्त्रः पिता मधुमान्दो बृहस्पतिर्मधुवागुं सूर्यः माद्दीर्घावो भवन्तु नः मधु मधु मधु
सर्वं मधुत्वं नैवेद्यानन्तरं शुद्ध आचमनीयं समर्पयामि आवाहना सर्वाभ्यो देवताभ्यो नमो नमः नैवेद्यानन्तरं शुद्धाग्निं समर्पयामि सर्वोपचारबोधान् समर्पयामि सर्वापराधक्षमापणार्थे कर्पूरमङ्गलनीराजनं सन्दर्शयामि ॐ राजाधिराजाय प्रसज्ञसाहिरे नमः वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरा वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ सोमो वा एतस्य राज्यमार्गे यो राजा सम्राज्यो वासो मे न विदते देवस्वामेतानि हवीकं शिववन्ते एतावन्तो वै देवानागं सवाः तयेवास्मै सवां प्रयच्छन्ते तयेनं प्रस्सवन्ते राज्याय देवसो राजा भवति सद्गुरुसाईनाथ महाराज की अपराध क्षमापणार्थे कर्पूरज्योतिः प्लीज स्टैंड अप केयूरहार केयूरकटक श्रीवत्सकौस्तुभमुक्तादामोदरवन्द्र पीताम्बरकान्तिर्ननोभराज्यपरिदिव्यभूषण अलङ्कारासुरमन्त्रासुरङ्गी विश्वतयादे हरिः ओं ॐ मम आत्मे वक्षो विहवेश्वस्वयं त्वेन्धानास्तनकं क्षेमा मह्यं नमन्तां प्रतिशश्चतस्त्रस्त्वयाध्यक्षेण प्रतनादियेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरुगोपमस्तमह्यं वातः पवतां कामे तस्मिन् ॐ यो वां पुष्पं वेदा पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा वां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनं आयतनवान् भवति य अग्निरायतनं वेदा आयतनवान् भवति आपो वाग्निरायतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति वायुर्वा अपामायतनं आयतनवान् भवति य वायोरायतनं वेदा आयतनवान् भवति आपो वै वायोरायतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति असौ वै तपन्नवामायतनं आयतनवान् भवति यो विश्वतपद आयतनं वेदा आयतनवान् भवति आपो वा विश्वतपद आयतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति चन्द्रमा वा अपामायतनं आयतनवान् भवति यश्चन्द्रमसायतनं वेदा आयतनवान् भवति आपो वै चन्द्रमसायतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति नक्षत्राणि वा अपामायतनं आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेदा आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति पर्जन्यो वा अपामायतनं आयतनवान् भवति यः पर्जन्यस्यायतनं वेदा आयतनवान् भवति आपो वै पर्जन्यस्यायतनं आयतनवान् भवति य एवं वेदा यो वामायतनं वेदा आयतनवान् भवति संवत्सरो वा अपामायतनं आयतनवान् भवति यः संवत्सरस्यायतनं वेदा आयतनवान् भवति आपो वै संवत्सरस्यायतनं आयतनवान् भवति य एवं वेदा यो ओप्सनाभं प्रतिष्ठितां वेदा प्रत्येव तिष्ठते राजाधिराजाय प्रसज्ञसाहिरे नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरा वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि सोचितविविधविचित्रानन्ताश्चर्यनित्यनिरवज्रदशोज्जल्यक्रीडमकटचूडामृतं समग्रकुण्डल केयूरहार केयूरकटक श्रीवत्सकौस्तुभमुक्तादामोदरमन्दरपीताम्बरकाञ्चीर्णनूराज्यपरिदिव्यभूषण अलङ्कारासनमन्त्रासरङ्गी पुष्पदयानिदे हरिः ओं ऋग्वेदप्रियार्वेदमोदार्य ॐ अग्निवीडे पुरोहितं यज्ञस्यादेव पृथ्वीजं होतार्मत्तदातमं हरिः ओं स्वस्ति यजुर्वेदप्रियाय यजुर्वेदमोदार्य ॐ विषयत्वोर्देत्वा वायुवस्तो वायुवस्तदेवो वस्तविदा प्रार्पयितश्रेष्ठतमाय कर्मण आप्यायद्धमग्न्यादेव वागमोच्चस्पते
पयस्वदे प्रजापति रनमीवाय क्ष्मामावस्तेन ईशतमागशकं सारद्रस्य हेतिः परिवावृत्त द्रवा अस्मिन् गौगतास्यादपक्वे यजमानस्य पशून् पाहि हरिः ओं स्वस्ति सामवेदप्रिया सामवेदमुदार्य ॐ मग्न आयाहि वीतये गणानो हव्यदातये निहोता सत्स्यबर्हिषि हरिः ओं स्वस्ति अथर्वणवेदप्रिया तन्वीदमुदार्य ॐ शन्ना देवी वृष्टय आपो भवन्तु पीतये संयोर्विस्रवन्तनः हरिः ओं स्वस्ति उरगभूषणप्रिया उपनिषद्वाक्यमुदार्य पौनित्यग्रे व्याहरे नमैति पश्चात् नारायणागेत्युपरिष्टातो विद्येकाक्षरं नमैति द्वे अक्षरे नारायणागेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो वै नारायणस्याष्टाक्षरं पदमत्येति अनवद्रवः सर्ववागिरीति विन्दते प्राजापत्यगं रागिस्पोषङ्गो कृत्यं तताम्रदत्तमष्टते तताम्रदत्तमष्टत इति य एवं वेद इत्युपनिषत् हरिः ओं स्वस्ति देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटिब्रह्माण्डनायक सर्वोपचारान् समर्पयामि उपचारापदेशेनागतान् हरहरमयापचारान् निवान् तद्वान् क्षमस्वपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षरक्षोजनात्र स्वस्ति प्रजापतिः परिपालयन्तां यागीरमार्गीर महिमहीषाः नो ब्राह्मणेभ्यः शुभमस्तु लोकाः समस्ताः सुखिनो भवन्तु काले वर्षदपर्जन्यः पृथिवी सस्यधारिणी देशोऽयं शुभरीतः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तवोत्रिणः अदनाः सदनाः सन्तु जीवन्ति शरदां शतं कावेरी वर्धतां काले काले वर्षति वासवः श्रीरङ्गनाथो जयिता श्रीरङ्गश्रीस्तवर्धतां हेसेर्वडि ॐ भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि भगवान् पवित्रं वासुदेवं पवित्रं त्वत्पादो पवित्रं त्वत्पादोदकं पवित्रं ॐ तत्सत् सर्वं श्री कृष्णार्पणमस्तु नारायण अखिलगुरो भगवन्नमस्ते भगवन्नमस्ते सद्गुरु श्री साईनाथ स्वामिने नमः मनसा अभीष्ट प्रार्थन प्रदक्षिण नमस्कार पुष्पांजलिं समर्पयामि। Please do the प्रदक्षिण नमस्कारं। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापविद्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवा शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन दैवला श्री सद्गुरु साईनाथ महाराज की जय।
இது போட்டு அடிச்சது மட்டும் ನಮಸ್ಕಾರ ಮೇಡಮ್. It's a line.